मुक्तकमङ्गलम् श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् लक्ष्मीचरणालक्षाङ्कसाक्षी श्रीवत्सवक्षसे क्षेमाङ्कराय सर्वेषां श्रीरङ्गेशाय मङ्गलं श्रियःकान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् अस्तु श्रीस्तनकस्तूरी वासनावासितोरसे श्रीहस्तिगिरिनाथाय देवराजाय मङ्गलम् कमलाकुचकस्तूरी कर्दमाङ्कितवक्षसे यादवाद्रिनिवासाय सम्पत्पुत्राय मङ्गलम् श्रीनगर्यां महापूर्यां ताम्रपर्णुत्तरे तटे श्रीतिन्त्रिणीमूलधाम्ने शठकोपाय मङ्गलम् श्रीमत्यै विष्णुचित्तार्यमनोनन्दनहेतवे नन्दनन्दनसुन्दर्यै गोदायै नित्यमङ्गलम् श्रीमन्महाभूतपुरे श्रीमत्केशवयज्वनः कान्तिमत्यां प्रसूताय यतिराजाय मङ्गलम् मङ्गलाशासनपरैः मदाचार्यपुरोगमै सर्वैश्च सत्कृतायास्तु मङ्गलम् पितृब्रह्मोपदेष्ट्रे मे गुरुवे दैवताय च प्राप्याय प्रापकायास्तु वेङ्कटेशाय मङ्गलम् श्रीमते रम्यजामातृमुनीन्द्राय महात्मने श्रीरङ्गवासिने भूयात् मङ्गलम् नित्यमङ्गलम्